पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अस्तु, सर्वे यथा प्रथमम् अहं वक्तव्यं, कृपया सर्वे वीडियो उद्घाटयतु। अन्ये कोऽपि अहं भित्तितः वक्तव्यं वदामि, सम्यक् अस्ति वा? वदतु। अन्ये कोऽपि नागच्छति चेत् किमपि अहं पाठं पाठयिष्यामि। सम्यक् सर्वे कृपया वीडियो उद्घाटयतु। अर्चना भगिनी सम्यक्, लक्ष्मी भगिनी, कस्तूरी भगिनी, अन्ये सर्वे कृपया वीडियो उद्घाटयतु। आडियो म्यूट् मध्ये। अस्तु, वदन्तु। प्रथमम् अहं वदामि, एकवारं पुनस्मारणं कृत्वा अग्रे गच्छामः। सः, एषः, एषः, सः, एषा, सा, एतत्, तत्। किं, कः, का, किं? प्रश्नं पृच्छति चेत् कः, का, किम्? एषः दर्पणः। एषः सर्वे सम्यक् रूपेण दृश्यते वा? दर्शयति वा? आं वा न? महोदये। अभिनयं करोतु, थम्स् अप् करोतु। अस्तु, धन्यवादः। एषः दर्पणः। एषः दर्पणः। सर्वे म्यूट् मध्ये उच्चैः वदन्तु। सम्भाषणवर्गस्य अपि सर्वैः मुखम् उद्घाटयतु, उद्घाट्य वदन्तु, उच्चैः वदन्तु। अस्तु। एषः दर्पणः। एषः दर्पणः। सः दर्पणः। सः दर्पणः। कः दर्पणः? कः दर्पणः? सः दर्पणः। कः दर्पणः? एषः दर्पणः। दर्पणः कः? एषः दर्पणः। दर्पणः कः? एषः दर्पणः। कः दर्पणः? एषः दर्पणः। अस्तु। चमसः। चमसः। एषः चमसः। एषः चमसः। सः चमसः। सः चमसः। एषः चमसः। सः चमसः। चमसः कः? सः चमसः। एषः कः? सः कः? सः कः? सः चमसः। चमसः कः? सः चमसः। एषः चमसः। चमसः कः? एषः चमसः। कः चमसः? एषः चमसः। पेटिका। पेटिका। पट्टाभिराम मैजिक अस्ति। पेटिका, खाली पेटिका, सर्वे जानते खलु? अस्तु। पेटिका। एषा पेटिका। एषा पेटिका। सा पेटिका। सा पेटिका। एषा का? एषा पेटिका। एषा का? एषा पेटिका। पेटिका का? एषा पेटिका। पेटिका का? एषा पेटिका। सा
पेटिका सा का सा पेटिका पेटिका का सा पेटिका एषा पेटिका सा पेटिका दर्वी दर्वी अस्तु वदन्तु अर्चना भगिनी वदन्तु अहम् अभिनयं करोमि वदन्तु एषा दर्वी दर्वी का पुनः एषा द्विवारं सा दर्वी द्विवारं वदतु सा दर्वी दर्वी का प्रथमं प्रश्नम् एषा का प्रथमं प्रश्नं वस्तु अस्तु एषा का एषा दर्वी एषा सा का सा दर्वी दर्वी का सा दर्वी दर्वी का एषा दर्वी का दर्वी एषा दर्वी उत्तमं धन्यवादः उत्तमम् अन्ये चक्रलक्ष्मी भगिनी वा अस्तु औषधं नास्ति कूपी वदतु एषा कूपी एषा सा योजयित्वा सम्पूर्णवाक्यं वदतु अस्तु अन्ये सर्वे म्यूट् मध्ये वदन्तु एषा का प्रथमं एषा कूपी प्रथमं एषा कूपी सा कूपी सा का द्विवारं 2 times द्विवारं 2 times सा कूपी सा कूपी प्रश्नं पृच्छतु एषा का उत्तरं सा एषा का एषा कूपी सा का एषा कूपी का एषा कूपी का कूपी एषा कूपी उत्तमं समानं उपयुज्य सा का सा कूपी कूपिका सा कूपिका सा कूपी काकूपी प्रश्नं काकूपी उत्तरं सा कूपी प्रथमं प्रश्नं एषा सा प्रथमं प्रश्नं पृच्छतु का प्रश्नं द्वितीयं प्रश्नं वस्तुं दर्शयित्वा वस्तुम् उत्तरं ददाति अस्तु धन्यवादः अनन्तरम् अग्रे रवि कृष्णवेणी भगिनी राजेश्वरी भगिनी मापिका एषा मापिका प्रथमं वस्तुं एषा मापिका द्विवारं
एषा मापिका एषा मापिका एषा एषा मापिका एषा मापिका मुखम् उद्घाटयतु सर्वे मौनं मास्तु अस्तु सर्वे जानन्ति खलु वीडियो उद्घाटयतु म्यूट् मध्ये मुखम् अपि उद्घाटयतु सा मापिका सा मापिका सा मापिका दीर्घं भवति सा मापिका नास्ति सा मापिका अस्तु महोदय सा मापिका प्रश्नं का एषा का उत्तरम् एषा का एषा मापिका एषा मापिका का मापिका का मापिका एषा मापिका एषा मापिका एषा का एषा का एषा का एषा मापिका एषा मापिका सा मापिका सा मापिका सा का सा मापिका उत्तमं सा का सा मापिका मापिका का मापिका का सा मापिका सा मापिका मापिका का मापिका का मापिका का सा ఈ సౌండ్ मापिका రావట్లేదురా सा मापिका उत्तमं చూడు సౌండ్ ఎలా వస్తుందో చూడు सम्यक् रूपेण शृण्वन्ति ఇప్పుడు वा అసమానైనా మీకు వేరే పనేగా బా अन्ये महोदय अहं वद अनुराधा भगिनी कृपया वीडियो उद्घाटयतु प्रथमं नाम वदतु फेनकं द्विवारं फेनकं फेनकं नास्ति एकनिमिषं फेनकं नास्ति फेनकं नास्ति फेनकं फलं फेनकं अस्तु महोदय अस्तु महोदय फेनकम् एतत् फेनकम् एतत् फेनकम् एतत् किम् द्विवारं वदतु हाँ महोदय एतत् फेनकम् एतत् फेनकम् एतत् तत् तत् फेनकं तत् फेनकम् एतत् किम् एतत् फेनकम् एतत् किम् एतत् किम् एतत् फेनकम् फेनकं किम् फेनकं फेनकं किम् एतत् फेनकम् तृतीयं प्रश्नं किं फेनकं किं फेनकं किं फेन एतत् फेनकं तत् फेनकं तत् तत् किं तत् फेनकं फेनकं किं तत् फेनकं परिवर्तनं भवतु किं फेनकं किं परिवर्तनं भवतु किं फेनकं तत् फेनकम् उत्तमं सर्वे अवगच्छन्ति खलु एषः सः एषा सा एतत् तत् कः का किं कः का किं पुल्लिङ्गः अस्ति चेत् एषः सः स्त्रीलिङ्गः अस्ति चेत्
एषा सा नपुंसकलिङ्ग अस्ति चेत् एतत् तत् प्रश्नः कः कः एषः सः कः एषा सा का एतत् तत् किम् सर्वे अवगतं वा नूतन पाठं पठिष्यामः अस्तु पुनः गणेशः गणेशः अस्ति गणेशः अस्ति गणेशः अस्ति गणेशः नास्ति गणेशः नास्ति गणेशः अस्ति अस्ति सर्वे अभिनयं कृत्वा वदतु अस्ति गणेशः अस्ति गणेशः अस्ति अस्ति गणेशः नास्ति गणेशः नास्ति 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 पेटिका अस्ति पेटिका अस्ति अस्ति पेटिका पेटिका नास्ति नास्ति पेटिका पेटिका नास्ति नास्ति उत्तमम् छत्रम् अस्ति छत्रम् अस्ति छत्रं नास्ति नास्ति छत्रं नास्ति छत्रं दृश्यन्तु महोदय अस्तु महोदय सर्वे सावधानेन शृण्वन्तु गणेशः अत्र अस्ति गणेशः अत्र अस्ति अत्र अस्ति सर्वे वदन्तु गणेशः अत्र अस्ति अत्र अस्ति अत्र अस्ति अत्र अस्ति दन्तकूर्चः अत्र अस्ति दन्तकूर्चः अत्र अस्ति दन्तकूर्चः अत्र अस्ति दन्तस्यूतः अत्र अस्ति दन्तकूर्चः कूर्चः दन्तकूर्चः अस्तु धन्यवादः दर्पणः अत्र अस्ति दर्पणः अत्र अस्ति वाक्यद्वयं दर्पणः अत्र अस्ति दर्वी दर्वी अत्र अस्ति दर्वी अत्र अस्ति पात्रं अत्र अस्ति पात्रम् अत्र अस्ति अहं वस्तुं दर्शयामि शृणोतु अहं वस्तुं दर्शयामि अत्र अस्ति योजयित्वा सम्पूर्णवाक्यं वदन्तु कृष्णः अत्र अस्ति कृष्णः अत्र अस्ति कृष्ण अत्र अस्ति पुस्तकम् अत्र अस्ति पुत्रम् अपि
ధన్యవాదాలు. अत्र अस्ति अपि न वक्तव्यं, प्रथमं न वक्तव्यम्. अस्तु. कूपी अत्र अस्ति रिन् फेनकं वस्त्रफेनकं अत्र अस्ति दूरवाणी अत्र अस्ति दूरवाणी अत्र अस्ति उत्तमम्. अत्र वदन्तु. अत्र अभिनयं कृत्वा अत्र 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 धन्यवादः. एकनिमिषम्. गणेशः तत्र अस्ति. गणेशः तत्र अस्ति गणेशः तत्र अस्ति दर्पणः तत्र अस्ति दर्पणः तत्र अस्ति तत्र अस्ति. सर्वे एल्बो कृत्वा तत्र तत्र दूरे अस्ति. तत्र तत्र पेटिका तत्र अस्ति. पेटिका तत्र अस्ति दूरे दूरे. पेटिका तत्र अस्ति पात्रं पात्रं तत्र अस्ति. अत्र अत्र नास्ति. तत्र अस्ति. तत्र अस्ति अन्ये कोऽपि वदतु वक्तव्यं. अत्र अत्र नास्ति. अत्र अत्र वदन्तु. अत्र दूरे अस्ति. द्वारं तत्र अस्ति. द्वारं तत्र अस्ति. शीतकं तत्र अस्ति. शीतकम् इत्युक्ते फ्रिड्ज्. शीतकं अस्ति. व्यजनं तत्र अस्ति. उपरि तत्र अस्ति. व्यजनम् इत्युक्ते व्यजनं तत्र अस्ति. तत्र उपरि नास्ति. तत्र अस्ति. वृक्षः अस्ति. वृक्षः अस्ति. अत्र पुनः अत्र तत्र अवगतम्.
अस्तु देवालयः अन्यत्र अस्ति अन्यत्र अस्ति देवालयः अन्यत्र अस्ति अन्यत्र अस्ति विद्यालयः अन्यत्र अस्ति रेलयानम् अन्यत्र अस्ति ताजमहल अन्यत्र अस्ति आग्रा अन्यत्र अस्ति मोदी महोदयः अन्यत्र अन्यत्र वाटिका अन्यत्र अस्ति अत्र अत्र तत्र अन्यत्र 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 देवालयः अन्यत्र अस्ति अत्र अत्र तत्र अन्यत्र अस्तु सर्वे अवगतम् कुत्र कुत्र भव वदतु अन्यत्र किं किम् अस्ति वदतु अन्यत्र किं किम् अस्ति एकमेकं अन्यत्र अस्ति रेलयानम् अन्यत्र अस्ति रेलयानम् अन्यत्र अस्ति सर्वे अभिनयं कृत्वा वदन्तु अन्यत्र अस्ति देवालयः अन्यत्र अस्ति देवालयः अन्यत्र अस्ति भिन्नं भिन्नं वाक्यं वदतु ग्रन्थालयः अन्यत्र अस्ति ग्रन्थालयः अन्यत्र अस्ति मम माता अन्यत्र अस्ति चलनचित्र अन्यत्र अस्ति चलनचित्रमन्दिरम् अन्यत्र अस्ति सिनेमा हाल् चलनचित्रमन्दिरम् अन्यत्र अस्ति चलनचित्रमन्दिरम् अन्यत्र अस्ति अन्यत्र अस्ति अस्तु वैद्यशाला अन्यत्र अस्ति वैद्यशाला अन्यत्र अस्ति उत्तमम् कार्यालयः अन्यत्र कार्यालयः अन्यत्र अस्ति पाठशाला अन्यत्र अस्ति पाठशाला अन्यत्र अस्ति महोदय क्रीडाङ्गणम् अन्यत्र अस्ति क्रीडाङ्गणम् अन्यत्र अस्ति अन्यत्र अस्ति अयोध्यानगरम् अन्यत्र श्रीनगरम् अन्यत्र अस्ति महोदय मिठाई दुकानम् इत्युक्ते मधुरं मधुर आपणिकम् अन्यत्र अस्ति मधुर विक्रयशाला विक्रयशाला इतोपि अस्तु एवमेव वक्तुं शक्यते अत्र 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 तत्र अन्यत्र अत्र तत्र अन्यत्र अत्र तत्र अन्यत्र तत्र अन्यत्र अहम् अभिनयं करोमि अत्र तत्र अन्यत्र अस्तु तत्र अन्यत्र अन्यत्र तत्र सम्यक् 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 देवः कुत्र अस्ति प्रथमं सर्वे म्यूट् मध्ये वदन्तु अहं वदामि अनन्तरं वदन्तु अस्तु देवः देवः कुत्र अस्ति कुत्र कुत्र अत्र अत्र अस्ति देवः सर्वे अस्ति सर्वत्र अस्ति सर्वत्र अस्ति
కొద్దిగా సంస్కృతం వచ్చిన వాళ్ళకి నా దయ ఉంచి నమస్కారము. మీరు కొత్త కొత్త పదాలు చెప్పారనుకోండి, నేర్చుకునే వాళ్ళకి చాలా కష్టం అవుతుంది. సంతి అవన్నీ నేను ఇక్కడ ఏమన్నా మాట్లాడానా? చెప్పండి మీరే కదా. మనం కొత్త వాళ్ళని ఉద్దేశించాలి. మనకు వచ్చింది మీకు వచ్చింది ఆనందం, కానీ కొత్త వాళ్ళు ఇప్పుడు మీరు సంతి అంటే కన్ఫ్యూజ్ అవుతారా అవ్వరా? సర్వే అనే పదం నేను ఎక్కడైనా వాడాను ఇక్కడ? నేను చెప్పినవి చెప్పటానికి ప్రయత్నం చేస్తున్నారు. సో వచ్చిన వాళ్ళు మంచిదే, రావటం మంచిదే, కాకపోతే వాళ్ళు కొద్దిగా నిగ్రహం అవ్వాలి. మనం ఏదో నిగ్రహం గురించి మాట్లాడుతూ ఉంటాం కదా, ఎక్కడో నిగ్రహం, ఇంద్రియ నిగ్రహం పక్కన పెట్టేయండి, ఇక్కడ నిగ్రహం ఉంచుకోవాలి. కనీసం మనకొచ్చు రాని వాళ్ళు మన తోటి ఉన్నారు, వాళ్ళకి నేర్పించడానికి ఈ శిక్షణ శిబిరము. మీకు వస్తే మీరు కూడా నేర్చుకోండి. అస్తు, ధన్యవాదः, క్షమ్యతాం. అస్తు. దేవः సర్వత్ర అస్తి. దేవः కుత్ర అస్తి? దేవः సర్వత్ర అస్తి. వాయుః కుత్ర అస్తి? వాయుః సర్వత్ర అస్తి. సర్వత్ర అస్తి. అభినయం అభినయం కరోతు. వాయుః సర్వత్ర సర్వత్ర అస్తి. వాయుః సర్వత్ర అస్తి. సర్వత్ర అస్తి. ప్రకాశः కుత్ర అస్తి? ప్రకాశः సర్వత్ర అస్తి. సర్వత్ర అస్తి. సర్వత్ర అస్తి. సర్వత్ర వదంతు వదంతు. సర్వత్ర సర్వే కుత్ర కుత్ర భవతి? కిం కిం సర్వత్ర భవతి? వదంతు వా. వాయుః ప్రకాశः. వాయుః ప్రకాశः. ప్రకాశः. దేవः. సర్వత్ర అస్తి. అన్యే నూతన పదం. ఆకాశः గగనం. ఉత్తమం భగిని. ఆకాశः సర్వత్ర అస్తి. పృథ్వీ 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 సర్వత్ర అస్తి. పృథ్వీ సర్వత్ర అస్తి. పృథ్వీ సర్వత్ర నాస్తి, జలమస్తి. జలం పృథ్వీ సర్వత్ర నాస్తి, ఆకాశం సర్వత్ర అస్తి. సర్వత్ర అస్తి. జలం సర్వత్ర చంద్ర జలం జలమపి సర్వత్ర నాస్తి. ఆకాశः సర్వత్ర అస్తి. మానవः. సర్వే కృపయా మానవः. మానవः अपि सर्वत्र नास्ति. अस्तु, सम्यक्, धन्यवादः. सर्वे कृपया म्यूट् मध्ये भवन्तु. पुनः एकवारम् अहं रटनाभ्यासं करोमि. अत्र अत्र तत्र अन्यत्र सर्वत्र సర్వత్ర కుత్ర कुत्र కుత్ర अत्र अत्र తత్ర अन्यत्र అన్యత్ర సర్వత్ర कुत्र కుత్ర कुत्र माड्युलेशन, वाइस माड्युलेशन. कुत्र प्रश्नवाचकम् अस्ति खलु? కుత్ర अत्र शीघ्रं शीघ्रं वदन्तु. अत्र तत्र अन्यत्र అత్ర कुत्र అన్యత్ర సర్వత్ర కుత్ర तत्र अत्र अहम् अभिनयं करोमि. అత్ర शीघ्रं वदन्तु. అత్ర తత్ర సర్వత్ర అన్యత్ర కుత్ర कुत्र कुत्र अहम् अपि अभिनयं करोमि भगिनी. కుత్ర కుత్ర शीघ्रं शीघ्रं. తత్ర అత్ర సర్వత్ర
అహమపి ఏకం గీతం దీది ఒక డౌట్ అన్యత్ర కిమస్తి భగిని దీది కిమస్తి భగిని ఓకే మహోదయ అన్యత్ర సందేహः అంతిమం అన్యత్ర మీనింగ్ somewhere else ఓకే ఓకే గ్రంథాలయ మోదీ మహోదయः కుత్ర అస్తి మోదీ మహోదయः అన్యత్ర అస్తి అన్యత్ర అస్తి అత్ర నాస్తి తత్ర నాస్తి సర్వత్ర నాస్తి అన్యత్ర అస్తి అన్యత్ర అస్తి కాశీనగరే కుత్ర అస్తి కాశీనగరే అన్యత్ర అస్తి అత్ర నాస్తి తత్ర నాస్తి సర్వత్ర నాస్తి అన్యత్ర అస్తి అస్తు అస్తు అంటే ఎక్కడ అని మీనింగ్ कृपया म्यूट मध्ये भवन्तु सर्वे एकं निमिषं म्यूट मध्ये भवन्तु अस्तु गीतं शृण्मः अत्र अस्ति नासिका सर्वे म्यूट मध्ये वदन्तु अत्र अस्ति नासिका म्यूट मध्ये भवन्तु अत्र अस्ति नासिका अत्र अस्ति नासिका नासिका तत्र अस्ति पेटिका तत्र अस्ति पेटिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः सर्वत्र अस्ति ईश्वरः अत्र अस्ति नासिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः अत्र अस्ति नासिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः अत्र अस्ति नासिका अत्र अस्ति नासिका अस्ति नासिका नासिका उत्र अस्ति पेटिका तत्र अस्ति पेटिका उत्र अस्ति वाटिका अन्यत्र अस्ति वाटिका उत्र अस्ति ईश्वरः सर्वत्र अस्ति ईश्वरः अस्तु सर्वे एकवारं पुनः एकवारं वदन्तु अहम् एकम् अन्म्यूट् करोतु VSL भगिनी VSL नाम किम् VSL भगिनी कृपया अन्म्यूट् करोतु सुशीला सुशीला भगिनी सुशीला भगिनी गीतं गायतु अभिनयं करोतु वीडियो उद्घाटयतु अत्र अस्ति नासिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः पुनः अत्र अस्ति नासिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः कुत्र अस्ति नासिका अत्र अस्ति नासिका कुत्र अस्ति वाटिका तत्र अस्ति पेटिका
कुत्रापि वाटिका अन्यत्रास्ति वाटिकास्ति ईश्वरः ఈశ్వరః అవగచ్చంతు సర్వే సమ్యక్ రూపేణ అవగచ్చంతు అస్తు అత్ర తత్ర అన్యత్ర సర్వత్ర కుత్ర అస్తు ఏక నిమిషం एकं स्क्रीन शेयर करोमि सर्वे दर्शयति वा अस्तु कृपया म्यूट मध्ये भवन्तु व्यक्तिपरिचयः पदपरिचयः पुनः अत्र तत्र योजयित्वा एकवारम् अभ्यासं कुर्मः सर्वे जानन्ति खलु सर्वे वयं सर्वे अभ्यासं कृतवन्तः पूर्वतनकक्षे अपि अस्तु बालकः युवकः पुरुषः वृद्धः अध्यापकः छात्रः सर्वे म्यूट मध्ये वदन्तु अस्तु गायकः नर्तकः वैद्यः आरक्षकः सैनिकः चित्रकारः बालिका श्रीलिंगं बालिका महिला महिला नास्ति अला नास्ति महिला वृद्धा गायिका गायकः गायिका अध्यापकः अध्यापिका छात्रः छात्रा जनकः जननी जनकः जननी पुत्रः पुत्री जननी पुत्री जनकः पुत्रः जननी पुत्री नर्तकी नर्तकः नर्तकी
చిత్రకారః చిత్రకారీ, నటః నటీ, వస్తుపరిచయః చమసః చమసః, చషకః కంసః, దర్పణః దర్పణః, స్యూతః స్యూతః, ధనస్యూతః ధనస్యూతః, తాళః తాళః, ఆసందః ఆసందః, ఆసందమంచః ఆసందమంచః, కటః కటః, శునకః శునకః, మార్జారः మార్జారः, బిడాలः సమానం భవతి, మార్జారः బిడాలः, छुरिका श्रीलिंगः वस्तुपरिचयः छुरिका, मापिका पांचालिका पांचालिका टॉय पांचालिका, कुंचिका कुंचिका, सिद्धवर्तिका सिद्धवर्तिका, स्थालिका स्थालिका, कपाटिका कपाटिका, द्विचक्रिका द्विचक्रिका, त्रिचक्रिका द्विचक्रिका, ऑटो रिक्शा त्रिचक्रिका, उत्पीठिका टेबल उत्पीठिका, सम्यक् वदतु महाप्राणः अल्पप्राणः दीर्घः ह्रस्वः संस्कृतेन आवश्यकमस्ति बहु आवश्यकमस्ति, अतः सर्वे सावधानेन प्रथमं शृण्वन्तु अनन्तरम् उच्चैः वदन्तु। जवनिका कर्टेन् जवनिका, लेखनी लेखनी, अंकनी अंकनी नास्ति लेखनी अंकनी अंकनी, महाप्राण नास्ति, कूपी कूपी, दूरवाणी दूरवाणी, दर्वी दर्वी, कर्तरी कर्तरी, चित्रं नपुंसकलिंग शब्दाः चित्रं, कंकणं कंकणं, पर्णं पर्णं, पत्रं समानं पर्णं, फलं फलं, पुष्पं पुष्पं, पुस्तकं पुस्तकं, व्यजनं व्यजनं, दूरदर्शनं
దూరదర్శనం. సంగణకం కంప్యూటర్. సంగణకం సంగణకయంత్రం ఇత్యోపి సమానం భవతి. సంగణకం. ద్వారం ద్వారం. వాతాయనం వాతాయనం కిటికీ విండో. వాతాయనం. చషకః అస్తి. చషకః అస్తి. స్థాళికా అస్తి. ఇదాनीं वयमेव वयं ज्ञातवन्तः. पुनः एकवारं स्मरणं कुर्मः. धनस्यूतः अस्ति. चषकः अस्ति. जलं नास्ति. चषकः अस्ति. जलं नास्ति. स्थालिका अस्ति. भोजनं नास्ति. स्थालिका अस्ति. भोजनं नास्ति. धनस्यूतः अस्ति. धनं नास्ति. तालः अस्ति. कुञ्चिका नास्ति. तालः अस्ति. कुञ्चिका नास्ति. अत्र तत्र अन्यत्र सर्वत्र कुत्र. बालिका अत्र अस्ति. समीपे. बालिका अत्र अस्ति. बालकः तत्र अस्ति. दूरे. बालकः तत्र अस्ति. गजः अन्यत्र अस्ति. अन्यत्र अस्ति. गजः अन्यत्र अस्ति. ईश्वरः कुत्र अस्ति. ईश्वरः सर्वत्र अस्ति. सर्वत्र अस्ति. ईश्वरः सर्वत्र अस्ति. चित्रं दर्शयतु प्रथमं. सर्वत्र ईश्वरः अस्ति. सर्वत्र अस्ति. करदीपिका अत्र अस्ति. विमानं तत्र अस्ति. करदीपिका अत्र अस्ति. विमानं तत्र अस्ति. एकनिमिषं. करदीपिका अर्थात् महोदय टार्च लाइट दर्शयतु. चित्रं दर्शयतु. अस्तु. पुनः एकवारं. करदीपिका अत्र अस्ति. अस्तु. विमानं तत्र अस्ति. दूरे. विमानं दूरे अस्ति. तत्र अस्ति. वृक्षः अन्यत्र अस्ति. वृक्षः अन्यत्र अस्ति. ईश्वरः कुत्र अस्ति. ईश्वरः सर्वत्र अस्ति. ईश्वरः सर्वत्र अस्ति. अस्तु. अस्तु. सङ्गणकम् अर्थ. सङ्गणकम् इत्युक्ते कंप्यूटर. कंप्यूटर. गणकयन्त्रम् इत्युक्ते क्याल्कुलेटर. गणनम्. अस्तु. अस्तु. अस्तु महोदय अन्यत्र एकनिमिषं. 5 निमिषाः अस्ति. 5 निमिषाः अस्ति. एकनिमिषम्. अन्यत्र इत्युक्ते मम दृष्टिः नास्ति. मम अहं न द्रष्टुं शक्यते. अहं न द्रष्टुं शक्यते. न शक्यते. अन्यत्र. अन्यत्र बहु दूरम् अस्ति. अन्यत्र अहं न द्रष्टुं शक्यते. तत्र अहं द्रष्टुं शक्यते किन्तु दूरे अस्ति. किन्तु दूरे अस्ति. समीपे अत्र. अवगतम्. अहं शान्तिमन्त्रं वदामि. अनन्तरं प्रश्नः अस्ति चेत् पृच्छतु.
सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु धन्यवादः प्रश्नः अस्ति चेत् पृच्छतु यः कोऽपि प्रश्नाः सन्ति पृच्छन्तु नो चेत् अग्रिमकक्षे पुनर्मिलामः राजेश्वरी भगिनी पूर्वं तृतीयप्रश्नः अर्थं तृतीयप्रश्नाः एषः कः तृतीयप्रश्नः एषः एकनिमिषम् एषः गणेशः एषः कः प्रथमप्रश्नम् एषः कः एषः गणेशः कः गणेशः वेर् इस् गणेश वेर् इस् गणेश हू इस् वेर् इस् गणेश इस् एषः कः एकनिमिषम् एषः गणेशः ही इस् गणेश ఇతను ఈయన గణేశుడు అని చెప్తున్నాను ఏషః గణేశః ఏషః కః హూ ఈజ్ హీ ఇక్కడ ఉన్నది ఎవరు ఏషః ఇక్కడ ఉన్నది ఎవరు ఉత్తరం ఏషః గణేశః గణేశః కః గణేశుడు ఎక్కడ ఉన్నాడు ఇక్కడ ఉన్నాడు అంటే ఏషః గణేశః కః గణేశః గణేశ కహ గణేశ సమానం భవతి అస్తు గణేశుడు ఎక్కడున్నాడు ఎక్కడ గణేశుడు ఉన్నాడు సమానం భవతి ఇక్కడ ఎవరున్నారు తృతీయం ప్రశ్న గణేశుడు ఉన్నాడు ఏషః గణేశః కహ గణేశః ఏషః గణేశః గణేశః కహ ఏషః గణేశః కహ గణేశః ఏషః గణేశः సమానం భవతి ఏషా ఏతత్ సహ సా ఏషః గణేశः కః గణేశः ఏషః గణేశः ఉత్తరం ఏషः గణేశः కః గణేశः గణేశः కః అస్తు మహోదయ ఏషः కః తృతీయం ప్రశ్నం ఏషः కః ఏషः కః ఏషः గణేశः కః గణేశः ఏషः కః एषः गणेशः अस्तु लिखतु टिप्पणीं लिखतु अस्तु वर्गमध्ये टिप्पणीं लेखनीं समीपे स्थापयतु लिखतु अनन्तरम् अभ्यासं कुर्वन्तु चेत् सर्वे आगच्छति चिन्ता मास्तु मन्दं शनैः वयं अस्तु धन्यवादः रजनी भगिनी